शिवपञ्चाक्षरीस्तोत्रम् ॐ नमः शिवाय शिवाय नमः ॐ ॐ नमः शिवाय शिवाय नमः ॐ नागेन्द्रहराय त्रिलोचनाय भस्माङ्गरागाय माहेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रमतनाथमहेश्वराय मन्दारमुख्य बहु पूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनां च बृन्द सूर्याय दक्षात्भरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै सिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैस्वानरलोचनाय तस्मै अकाराय नम शिवाय यज्ञस्वरूपाय जटादराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पटेश्चिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते